रामायण का पाठ करने से, एक श्लोकी रामायण श्रवण करने से सभी कामनाओं की पूर्ति होती है तथा मर्यादा पुरुषोत्तम भगवान श्री राम की कृपा मिलती है। और विजयदशमी के दिन यदि इसका कोई श्रवण करता है तो इसका विशेष लाभ है। इस दिन मर्यादा पुरुषोत्तम भगवान श्री राम ने राक्षस राज रावण का वध किया था। आदौ राम तपो वनादिगमनम् हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव सम्भाषणं बाली निग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपो वनादिगमनम् हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव सम्भाषणं बाली निग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपो वनादिगमनम् हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव सम्भाषणं बाली निग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव सम्भाषणं बाली निग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव सम्भाषणं बाली निग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं
समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ
समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम्
सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा
एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चात्
वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम्।                                                                                                            आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम्।
निग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम्
सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम्
एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद्
पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणम्
काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनं
सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनम् एतद्विरामायणम् पश्चाद् रावणकुम्भकर्णहननम् एतद्विरामायणम् आदौ रामतपो वनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालीनिग्रहणं समुद्रतरणं